श्री ललिता दिव्य सहस्रनाम स्तोत्र महामंत्रस्य स्वजिन्यादिवाक्ये विषयः अनुष्ठुप्छन्दः श्री ललिता पराभट्टारिका महात्रिपुरसुन्दरी देवता अयं वेदं श्रीं सिद्धिः सौभवेलकं मम चतुर्विधफलपुरुषार्थ सिद्ध्यते जपे विनियोगः ज्ञानं सिन्दूरारुणविग्रहं त्रिनयनं माणिक्यमौलिस्फुरतारानायकशेखरं स्मितमुखीमावीरवक्षोरुहं पाणिभ्यामलिपूर्णरत्नशतकं रत्नोत्पलं बिभ्रतिम् सौम्याग्रस्तरक्तशरणं ध्याये परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं कृतवासाङ्कुशपुष्पबाणचापं मणिमादिविराकृतं मयूर्यैरहमित्येव विभावये भवानीं ध्याये पद्मासनस्थं विकसितवदनं पद्मपत्रायताक्षीं हेमाभावेतवस्त्रं करकलितरसद्वेग पद्मापरागे सर्वालङ्कारयुक्तं सकलमभयदापट्टनं गां भवानीं देवीज्यां शान्तमूर्तिं सकलसुरलतां सर्वसम्पद्रदातिं कुङ्कुमविलेपनामलिकस्तुम्बिकस्तूरिकां समन्तरहस्तिलेखनं सदरचापपासंकुशम् अशेषजनमोहिनी वरुणमाल्यभूषोज्ज्वलं जपाकुसुमपासुरं जपनिधेश्वरीरम्बिकाम् श्रीललिता सहस्रनामस्तोत्रप्रारम्भः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमाता श्रीमहाराजे श्रीमत्सिंहासनेश्वरी जगन्निकुण्डसम्भोगा देवकार्यसमुद्यता पूज्यद्वानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या गोदाकारं कुसोदरा मनोरूढेषुगोरण्डा पञ्चतन्मात्रसायका श्रीदारुणप्रभापुरा मध्यब्रह्माण्डमण्डला चम्पकाशोकपुन्नाका सौगन्धिकलसस्कसा सूर्यबिन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजा दटिहस्तरशोभिता मुखचन्द्रकलङ्काका मृगनाभिविशेषका वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाहा चलन्मेनावलोकना नवचम्पकपुष्पाः नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभूषिता कलङ्कमञ्जरीकृता कर्णपूरमनोहरा काटङ्कयुगलीभूता तपनोरुकमण्डला पद्मरागशिलादक्षा परिवारिकपोलभूः नवविग्रहविग्रश्री नैकारिरतनज्जला शुद्धविद्या पुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीळिकामोदा समाकर्षतिरन्दर निजकल्लापमाधुर्या विनिवृत्तिरगच्छति मन्दस्मितप्रभापूरा मध्यच्छापे समानसा अनाकलितसादृश्या सुमुखश्रीविराजिता कामे सबद्धमाङ्गल्या स्तोत्रशोभितकन्धरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नग्रैवेयचिन्ताकालोलमुग्धाफलान्विता कामेश्वरप्रेमरत्नामणिप्रतिमणस्तरी नाभ्यालवालरोमाणे लताफलकुशद्वयी लक्ष्यरोमलताधारा साम्बमुन्मेयमध्यमा स्तनभारतनध्वज्य कण्ठबन्धवळित्रय अरुणारुणकौस्तुम्भा वज्रभासकटीतटी रत्नकिङ्किणिकारम्या रसनादाम्बभूषिता कामे सज्ञातसौभाग्या मातवोरुद्वयान्विता माणिक्यमकुटाकारा
జానుద్వయ విరాజిత ఇంద్రగోప పరిక్షిత స్తనతోణాభజంగిత గోళకుల్ప గోపకృష్ణ జయిష్ణు ప్రవదాన్విత నఖదీతి సంచన్న నమజ్జనతమో గుణ ఫలద్వయ ప్రభాజాల పరాకృత సరోరుహ సింజానమణి మంజీర మండిత శ్రీపదాంబుజ మరాళీ మందగమన మహాలావణ్య సేవదిః సర్వారుణానవద్యాంగి సర్వాభరణభూషిత శివకామేశ్వరాంగస్థ శివ స్వాధీన వల్లభ సుమేరు శృంగ మధ్యస్థ శ్రీమన్నగరనాయిక చింతామణి బృహంతస్థ పంచబ్రహ్మాసన స్థిత మహాపద్మాటవీ సంస్థ కదంబ వనవాసిని సుధాసాగర మధ్యస్థ కామాక్షి కామదాయిని దేవర్షి గణ సంఘాత సూర్యమానాత్మ వైభవ భండాసుర శక్తి సేన